ओम श्री गुरुभ्यो नमः। हरि ओम। प्राक्कक्षायां अन्वयः को भवति नैयायिकमते लिङ्गर्थस्य अन्वयः को भवति इत्यादि निरूप्य तदुत्तरकाले तस्य मतस्य खण्डनम् आरब्धमासीत्। तत्र शक्तित्रयकल्पने गौरवम् एवञ्च बलवदनिष्ठ अननुबन्धित्वे शक्तिस्वीकारः व्यर्थः, यतो हि तज्ज्ञानस्य कारणत्वं न स्वीक्रियते चेदपि चलति। प्रतिबन्धकं किञ्चित् स्वीकृत्य तदभावः कारणमित्यपि वक्तुं शक्यते इत्यंशः निरूपितः। इदानीं किञ्च इत्येवं रीत्या इतोपि दूषणानि उच्यन्ते। दूषणान्तरस्यापि तत्र निरूपणं क्रियते इत्येवमस्ति अत्र स्थितिः। अत्र किञ्च इति दूषणान्तरं किमर्थमुच्यते इति चेत् अत्र नैयायिकैः एवं परिहारः वक्तुं शक्यते। पूर्वं बलवदनिष्ठ अननुबन्धित्वज्ञानस्य कारणत्वं न स्वीक्रियते, अपि तु बलवदनिष्ठ अनुबन्धित्वज्ञानं प्रतिबन्धकं तदभावः स्वरूपसत्कारणमित्येवम् उक्तम्। इदम् अङ्गीकर्तुं न शक्यते। तत्र नैयायिकग्रन्थे एवं सामान्यतः उच्यते, अभावः ज्ञानं प्रतिबन्धकं तदभावः कारणम् इति स्वीकार्यं वा, अथवा तद्विरुद्धज्ञानं कारणम् इति स्वीकार्यं वा इति विषये तत्र कश्चन निर्णयः उच्यते तैः। बलवत् ज्ञानं प्रतिबन्धकम् इति यदि स्वीक्रियते, तत्र अनेकानि ज्ञानानि प्रतिबन्धकानि, अनेक आकारकाणि ज्ञानानि प्रतिबन्धकानि भवितुमर्हन्ति। यथा इदं बलवदनिष्ठ अनुबन्धी इति ज्ञानं भवितुमर्हति प्रतिबन्धकम्। इदं बलवदनिष्ठ अननुबन्धी न इत्यपि ज्ञानं प्रतिबन्धकं भवति। नाम अनुबन्धित्वप्रकारकज्ञानम्, अननुबन्धी न इत्येवं भेदप्रकारकज्ञानम् अपि तत्र वक्तुं शक्यते। अनन्तरं तदभावव्याप्य नाम तद्व्याप्यवत्ता निश्चयः अपि अस्ति चेत् अनुबन्धित्वव्याप्यमत्र किञ्चिदस्ति इति अपि निरूपणं कृत्वा अत्र वक्तुं नाम प्रतिबन्धः वक्तुं शक्यते। अवच्छेदकधर्मदर्शनविधयापि ज्ञानस्य प्रतिबन्धकत्वं सम्भाव्यते। तर्हि प्रतिबन्धकज्ञानम् अनेकविधं भवति। तेषाम् अभावः, तस्य एकस्य ज्ञानस्य अभावः, द्वितीयप्रतिबन्धकज्ञानस्य अभावः इत्येवं यदि कल्प्यते, अनेके अभावाः तत्र कारणीभूताः इत्येवं कल्पनीयमिति कृत्वा गौरवं भवति। तदपेक्षया ज्ञानं कारणम् इति स्वीक्रियते चेत् एकं ज्ञानं तत्र उक्त्वा एकस्यैव ज्ञानस्य कारणत्वम् उच्यते चेत् लाघवं भवति इत्येवं तत्र निरूपणं तेषां ग्रन्थे दृश्यते। तस्मात् बलवदनिष्ठ अनुबन्धित्वज्ञानं प्रतिबन्धकं चेत् अनुबन्धित्वज्ञानम् अनेकविधं भवितुमर्हति। अनुबन्धित्ववत्तानिश्चयः, अनुबन्धित्वव्याप्यवत्तानिश्चयः, अवच्छेदकधर्मदर्शनविधया इत्येवं रीत्या अनेकविधं ज्ञानं प्रतिबन्धकमिति वक्तव्यं। तेषां प्रतिबन्धकीभूतानां ज्ञानानाम् अभावश्च वक्तव्यः। अनेकेषाम् अभावानां कारणत्वकल्पने गौरवं भवति। तस्मात् बलवदनिष्ठ अननुबन्धित्वज्ञानम् एकं कारणम् इत्येवम् उच्यते चेत् लाघवं भवति इति यदि विचिन्त्यते, किञ्च इत्येवं दूषणान्तरं तत्र अभिधीयते इति। किञ्चैवं नैसमभिव्याहृत लिङ्गर्थ बलवदनिष्ठ अननुबन्धित्वप्रकारकशाब्दबोधे नैपदजन्य उपस्थितिः कारणम्।
इत्येवं कार्यकारणभावाः सप्तकार्यकारणभावाः भवन्ति इति अग्रे वक्तव्यमस्ति। नञ् समभिव्याहृत लिङ्गर्थबलवदनिष्ठ अननुबन्धित्वप्रकारकशाब्दबोधे नै शब्दः अस्ति, लिङ् अपि वर्तते। तादृशं वाक्यं किञ्चित् स्वीकार्यं, यथा न कलञ्जं भक्षयेत् इति वाक्यं। न कलञ्जं भक्षयेत् इति वाक्ये नै अपि वर्तते, लिङ् अपि वर्तते। अतः नै समभिव्याहृत लिङ् पदमत्र वर्तते। तादृशलिङ्गर्थः नै समभिव्याहृतलिङ्गः यः अर्थः सः बलवदनिष्ठ अननुबन्धित्वम् इति यः अर्थः अस्ति, तादृशबलवदनिष्ठ अननुबन्धित्वं नै समभिव्याहारस्थले लिङ्गर्थभूतबलवदनिष्ठ अननुबन्धित्वं क्व अन्वेति इति चेत् अभावे अन्वेति इत्येवं। पूर्वम् अत्र अयमंशः निरूपितः एव अस्ति। न कलञ्जं भक्षेदित्यादौ च नयर्थे अभावे सोऽपि न तृतीयस्यापि अपि तु बलवदनिष्ठ अननुबन्धित्वस्यैव इत्येवम्। अतः बलवदनिष्ठ अननुबन्धित्वरूपस्य अर्थस्य अभावे अन्वयः इष्यते। अतः कथं तत्र प्रकारविशेष्यभावः इति चेत् बलवदनिष्ठ अननुबन्धित्वनिष्ठप्रकारता निरूपित विशेष्यताश्रयः भवति अभावः। इदानीं प्रकारविशेष्यभावमादाय शाब्दबोधस्य पदार्थोपस्थितिः शाब्दबोधः पदार्थोपस्थितिः अनयोः कार्यकारणभावः कश्चन निरूप्यते। तादृशकार्यकारणभावे गौरवं स्यात् इत्येवं। तत्र शाब्दबोधस्य पदार्थोपस्थितेश्च कार्यकारणभावद्वयं वर्तते। एकम् आत्मानमादाय, अपरं विषयमादाय इत्येवं कार्यकारणभावद्वयं स्वीक्रियते। तत्र यस्मिन् आत्मनि समवायसम्बन्धेन पदार्थोपस्थितिरस्ति, तस्मिन् आत्मनि समवायसम्बन्धेन शाब्दबोधो भवति इत्येकः कार्यकारणभावः आत्मानमादाय। अपरः कार्यकारणभावः अस्ति पदार्थोपस्थितिः विषयतासम्बन्धेन यस्मिन् पदार्थे वर्तते, तस्मिन्नेव पदार्थे विषयतासम्बन्धेन शाब्दबोधो भवति इत्येवं विषयतासम्बन्धमादाय विषयमादाय कार्यकारणभावः अपरः। प्रथमस्य का अपेक्षा इति चेत् एकस्य चैत्रपुरुषस्य यदि पदार्थोपस्थितिरस्ति, मैत्रस्य शाब्दबोधः न भवति इति कृत्वा एकस्मिन्नेव आत्मनि द्वयमपेक्षते इति कृत्वा प्रथमः कार्यकारणभावः स्वीक्रियते। द्वितीयः विषयमादाय किमर्थम् इति चेत् चैत्रस्यैव घटोपस्थितिर्वर्तते, पटविषयकशाब्दबोधः चैत्रस्य न भवति। यद्विषयकपदार्थोपस्थितिरस्ति तद्विषयकः एव शाब्दबोधो भवति। एतदुपपादनार्थं विषयमादायापि कार्यकरणभावः निरूप्यते इत्येवं वस्तुस्थितिरस्ति। तत्र विषयमादाय यः कार्यकारणभावः सः कथमुच्यते इति चेत् शाब्दबोधः विषयतासम्बन्धेन पदार्थे भवति। तत्रापि विषयतासम्बन्धेन सर्वेषु पदार्थेषु भवति। सर्वेषु पदार्थेषु नाम शाब्दबोधे यावन्तः पदार्थाः भासन्ते तेषु सर्वेष्वपि पदार्थेषु भवति। तथापि तत्र विशेषतः निर्णयार्थं विषयतासम्बन्धः ईषत् परिष्क्रियते। तत्तदर्थनिष्ठप्रकारतानिरूपितविशेष्यतासम्बन्धः इत्येवं। तेन शाब्दबोधः एकस्मिन्नेव विषये आनीतः भवति। तस्मिन् विषये पदार्थोपस्थितिः तत्पदजन्यपदार्थोपस्थितिरस्ति इति वक्तुं शक्यते। अन्यथा किं भविष्यति? इदानीं रामः ग्रामं गच्छति इति यदि स्वीक्रियते, तत्र ग्रामरूपे पदार्थेपि शाब्दबोधः विषयतासम्बन्धेन अस्ति। अतः शाब्दबोधः विषयतासम्बन्धेन ग्रामरूपपदार्थे अस्ति, तत्र रामपदजन्यपदार्थोपस्थितिर्नास्ति इत्येवं व्यभिचारः स्यात्। अतः किं स्वीक्रियते? विशेषतः तत्तत् तादृशप्रकारतानिष्ठप्रकारता
विशेषतासम्बन्धेन इत्येवमादाय अत्र निरूपणशैली अस्ति। विशेषतः शाब्दबोधः अस्मिन्नेव अर्थे आनेयः इत्येवं वक्तुं तथा निरूपणम् अत्र एतैः क्रियते। तद्वदत्र इदानीं चिन्त्यं नैसमभिव्याहृत लिङ्गर्थबलवदनिष्ठ अननुबन्धित्वप्रकारकशाब्दबोधः इत्यनेन तादृशबलवदनिष्ठ अननुबन्धित्व नैसमभिव्याहृतलिङ् इत्यनेन नकलञ्जं भक्षेदिति वाक्यं स्वीकार्यं। तत्र लिङ्गर्थः यः बलवदनिष्ठ अननुबन्धित्वरूपः अर्थः अस्ति तन्निष्ठप्रकारता निरूपितविशेष्यता अभावे अस्ति। स्पष्टं? तो हि अभावे बलवदनिष्ठ अननुबन्धित्वरूपः अर्थः अन्वेति। अतः बलवदनिष्ठ अननुबन्धित्वप्रकारक इत्यनेन तादृशप्रकारता निरूपितविशेष्यता अभावे अस्ति। एतादृश अननुबन्धित्वनिष्ठप्रकारतानिरूपितविशेष्यता सम्बन्धेन शाब्दबोधः अभावे आनीयते। विषयमादाय कार्यकारणभावश्चिन्त्यते। शाब्दबोधः स्य अधिकरणं शाब्दबोधस्य अधिकरणं भवति इदानीं विषयतासम्बन्धेन अभावः। कथं शाब्दबोधः अभावे आनीयते? विशेष्यतासम्बन्धेन आनीयते। अभावे शाब्दबोधनिरूपितविशेष्यता अस्ति। कीदृशी विशेष्यता सा इति चेत् बलवदनिष्ठ अननुबन्धित्वनिष्ठप्रकारता निरूपितविशेष्यता अस्ति। अतः शाब्दबोधनिरूपिताया बलवदनिष्ठ अननुबन्धित्वनिष्ठप्रकारता निरूपितविशेष्यता सा अभावे वर्तते इत्येवं कथनेन शाब्दबोधः अभावे वर्तते इत्येवम् अंशः द्योतितः। तत्र कारणमपेक्षते। कार्यं विषये आनीतं कारणमुच्यते। अभावः केन पदेन उपस्थीयते इति चेत् नैपदेन उपस्थीयते इति कृत्वा तत्र नैपदजन्य उपस्थितिः विशेष्यतासम्बन्धेन कारणं भवति। अभावे पदार्थोपस्थितिविषयत्वमप्यस्ति। कीदृशपदार्थोपस्थितिः इति चेत् नैपदजन्यपदार्थोपस्थितिः। नैपदजन्यपदार्थोपस्थितौ अभावः विषयः इति कृत्वा तादृश उपस्थितिः विशेष्यतासम्बन्धेन अभावे वर्तते इति कृत्वा शाब्दबोधः अपि तादृशबलवदनिष्ठ अननुबन्धित्वनिष्ठप्रकारतानिरूपितविशेष्यतासम्बन्धेन अभावे अस्ति। नैपदजन्य उपस्थितिरपि विशेष्यतासम्बन्धेन अभावे अस्ति इति कृत्वा एतादृशप्रकारविशेष्यभावमादाय एकः कार्यकारणभावः सम्पन्नः। तत्र प्रकारविशेष्यभेदे सति शाब्दबोधीयकार्यकारणभावोऽपि भिद्यते। अयमंशः मनसि स्थापनीयः अस्ति। बलवदनिष्ठ अननुबन्धित्वम् अभावे अन्वेति चेत् एकः प्रकारविशेष्यभावः सम्पन्नः इति कृत्वा एकः कार्यकारणभावः अत्र निरूपितः। द्वितीयः अंशः द्वितीयः कार्यकारणभावः नैसमभिव्याहृत बलवदनिष्ठ अननुबन्धित्व अतिरिक्तलिङ्गर्थप्रकारकशाब्दबोधे धातुजन्योपस्थितिः कारणम् एवम्। अत्र पूर्वोक्तरीत्या प्रकारविशेष्यभावः भिद्यते चेत् कार्यकारणभावः भिद्यते। अत्र नैसमभिव्याहृतलिङ्गर्थस्थले एव विचारः। नकलञ्जं भक्षेदित्यस्मिन् स्थले एव विचारः। बलवदनिष्ठ अननुबन्धित्वस्य अभावे अन्वयः उक्तः। तेन एकः प्रकारविशेष्यभावः तदनुसारेण एकः कार्यकरणभावः उक्तः। परः अंशः अस्ति बलवदनिष्ठ अननुबन्धित्वम् इति अर्थं त्यक्त्वा कृतिसाध्यत्वम् इष्टसाधनत्वम् इति यदर्थद्वयमस्ति तत् धात्वर्थे अन्वेति इति पूर्वं निरूपितम्। इष्टसाधनत्वस्य कृतिसाध्यत्वस्य च धात्वर्थे अन्वयः अस्ति इति अत्र एकः प्रकारविशेष्यभावः अस्ति। वस्तुतः द्वयमस्ति। इष्टसाधनत्वं प्रकारः कृतिसाध्यत्वं प्रकारः इति प्रकारद्वयमस्ति। तेन प्रकारविशेष्यभावद्वयं भवति यद्यपि तथापि तयोः अनुगमः अत्र कर्तुं शक्यते इति कृत्वा तदनुसारेण इष्टसाधनत्वकृतिसाध्यत्वप्रकारकशाब्दबोधः स च विशेष्यतासम्बन्धेन धात्वर्थे वर्तते। यतोहि इष्टसाधनत्वकृतिसाध्यत्वयोः
धात्वर्थे अन्वयः इष्यते चेत् इष्टसाधनत्व कृतिसाध्यत्व इत्येतद् उभयनिष्ठप्रकारता नाम वस्तुतः प्रकारताद्वयमस्ति। तादृशप्रकारता निरूपितविशेष्यता आश्रयः भवति धात्वर्थः। यतोहि धात्वर्थे अन्वयः उच्यते। तर्हि शाब्दबोधः विषयतासम्बन्धेन विशेष्यतासम्बन्धेन नाम बलवदनिष्ट अननुबन्धित्वातिरिक्तलिङ्गर्थप्रकारक अयमेव अनुगमः क्रियते इत्युक्तं बलवदनिष्ठ अननुबन्धित्वं त्यक्त्वा अन्यः यः लिङ्गर्थः इत्यनेन इष्टसाधनत्वं कृतिसाध्यत्वं द्वयमपि एकयोक्त्या स्वीकर्तुं शक्यते। अननुबन्धित्वातिरिक्तलिङ्गर्थ नाम कृतिसाध्यत्वं बल इष्टसाधनत्वम् इत्येतत् द्वयं तन्निष्ठप्रकारतानिरूपितविशेष्यता धात्वर्थे अस्ति। तादृशविशेष्यतासम्बन्धेन शाब्दबोधः धात्वर्थे आनेतुं शक्यते। शाब्दबोधनिरूपितविशेष्यता धात्वर्थे अस्ति। सा च विशेष्यता पुनः कीदृशी? बलवदनिष्ठ अननुबन्धित्व अतिरिक्त लिङ्गर्थनिष्ठप्रकारता निरूपिता विशेष्यता इत्येवं शाब्दबोधः धात्वर्थे आनीतः। तस्मिन् धात्वर्थे कार्यभूतः शाब्दबोधः आनीतः। कारणीभूता उपस्थितिरानेतव्या अस्ति तदुच्यते धातुजन्य उपस्थितिः कारणं। धातुपदं यद्वर्तते भक्षयेदित्यत्र धातुः यः वर्तते तादृशधातुपदजन्याया पदार्थोपस्थितिः सा विशेष्यतासम्बन्धेन धात्वर्थे अस्ति इत्येवं कार्यकरणभावः द्वितीयः कार्यकरणभावः सम्पन्नः। प्रथमः कार्यकरणभावः नञ् स्थले बलवदनिष्ठलिङ्गर्थः यः बलवदनिष्ठ अननुबन्धित्वरूपः तस्य नयर्थे अभावे अन्वयः अस्ति इति कृत्वा तं प्रकारविशेष्यभावमादाय अतः द्वितीयः कार्यकारणभावः बलवदनिष्ठ अननुबन्धित्वं त्यक्त्वा यदर्थद्वयमस्ति कृतिसाध्यत्वम् इष्टसाधनत्वमिति तयोः धात्वर्थे अन्वयः भवति इति यः प्रकारविशेष्यभावः आगतः तमंशमादाय द्वितीयः कार्यकरणभावः अत्र निरूपितः अस्ति। इदानीं तृतीयः कार्यकरणभावः उच्यते। पूर्वं स्थलद्वये उभयत्र नञ् समभिव्याहारः अस्ति चेत् कार्यकरणभावः निरूपितः। इदानीं यदि नञ् समभिव्याहारः नास्ति तर्हि किं भवति इति चेदुच्यते नञ् असमभिव्याहृत लिङ्गर्थप्रकारकशाब्दबोधे धातुजन्योपस्थितिः कारणम् इत्येवं तत्र नञ् नास्ति लिङ् च वर्तते यजेत स्वर्गकामः इति स्वीकर्तुं शक्यते। स्वर्गकामो यजेत इत्यस्मिन् स्थले नञ् नास्ति लिङ् शब्दः वर्तते यजेत इति लिङ् अस्ति। लिङ् इत्युपलक्षणं तत्र लिङ् लोट् लेट् इति सर्वमत्र स्वीकर्तुं शक्यते। लिङ् इत्युपलक्षणं नञ् असमभिव्याहृत लिङ् भवति यजेत इत्यत्र लिङ् तदर्थः अस्ति इष्टसाधनत्वं कृतिसाध्यत्वं बलवदनिष्ठ अननुबन्धित्वम् इत्येतत् त्रितयमपि तत्र धात्वर्थे अन्वेति इति पूर्वं निरूपितं। यजेत स्वर्गकामः इत्यत्र ईषदपि बाधः नास्ति नाम ज्योतिष्टोमेन स्वर्गकामे यजेत इति भवतु तत्र ईषदपि बाधो नास्ति। तस्मात् तत्र त्रयाणामप्यन्वयः धात्वर्थे एव भवति इति पूर्वं निरूपितं व्युत्पत्तिवैचित्र्यम् अङ्गीकृत्य इत्येवं। तर्हि तादृशलिङ्गर्थः त्रितयमपि लिङ्गर्थः धात्वर्थे अन्वेति इति कृत्वा एकः प्रकारविशेष्यभावसम्पन्नः। वस्तुतः प्रकारविशेषभावत्रयमस्ति तत्र प्रकाराणाम् अनुगमः कर्तुं शक्यते लिङ्गर्थनिष्ठप्रकारता इत्येवं। लिङ्गर्थनिष्ठप्रकारता इत्यनेन एकयोक्त्यैव तिसॄणामपि प्रकारतानां ग्रहणं कर्तुं शक्यते। अतः लिङ्गर्थनिष्ठप्रकारता निरूपितविशेष्यता धात्वर्थे अस्ति यतोहि धात्वर्थे लिङ्गर्थस्य अन्वयः इति कृत्वा अयम् एकः प्रकारविशेष्यभावः सम्पन्नः लिङ्गर्थनिष्ठप्रकारता निरूपितविशेष्यताश्रयः भवति धात्वर्थः। तर्हि एतादृशविशेष्यतासम्बन्धेन शाब्दबोधः धात्वर्थे आनीयते। लिङ्गर्थनिष्ठप्रकारता निरूपितशाब्दबोधीया या विशेष्यता स धात्वर्थे अस्ति। तर्हि तादृशविशेष्यतासम्बन्धेन स्वनिरूपितविशेष्यता
लिङ्गर्थनिष्ठप्रकारता निरूपित स्वनिरूपिताया विशेष्यता एतादृशविशेष्यतासम्बन्धेन शाब्दबोधः धात्वर्थे आनीयते तस्मिन् धात्वर्थे धातुपदजन्योपस्थितिर्वर्तते धातुपद पूर्वोक्तया रीत्या अत्र यजि धातु पूर्वोक्तया रीत्या न क्षन्तव्यः पूर्वं तावत् भक्षण तत्र धातुरासीत् अत्र इदानीं यजेत इत्यत्र यजि धातुर्वर्तते अतः यजति धातोः यजति धातुजन्याय उपस्थितिरस्ति तादृश उपस्थितिः विशेष्यतासम्बन्धेन धात्वर्थे वर्तते यतोहि उपस्थितौ धात्वर्थः विशेष्यः धातुजन्योपस्थितौ धात्वर्थः विशेष्यः तस्मात् तादृशधातुजन्योपस्थितिः अपि विशेष्यतासम्बन्धेन धात्वर्थे अस्ति इति कृत्वा तृतीयः कार्यकरणभावः तत्र निरूपितः अस्ति अत्र प्रकारविशेषभावः अन्यादृशः सर्वत्र युष्माभिर्द्रष्टुं शक्यते स्थितिभेदे सति प्रकारविशेषभावः भिन्नः भिन्नः भवति प्रकारविशेषभावः भिद्यते चेत् कार्यकरणभावोऽपि भिद्यते इत्येवं नै असमभिव्याहृतलिङ्गर्थप्रकारकशाब्दबोधे धातुजन्योपस्थितिः कारणम् इत्येवं चतुर्थः कार्यकरणभावः उच्यते लिङ् असमभिव्याहृत नयर्थप्रकारकशाब्दबोधे प्रथमान्तपदजन्योपस्थितिः कारणम् एवम् तत्र आदिमेषु त्रिषु कार्यकारणभावेषु लिङ्गर्थं प्रकारीकृत्य तत्र प्रकारविशेषभावं सम्पाद्य कार्यकारणभावः उक्तः आदिमे कार्यकारणभावे लिङ्गर्थस्य नञस्थले लिङ्गर्थस्य बलवदनिष्ठ अननुबन्धित्वस्य अभावे अन्वयः अस्ति इति कृत्वेकः द्वितीये नञ्समभिव्याहृतस्थले लिङ्गर्थ बलवदनिष्ठ अननुबन्धित्वं त्यक्त्वा यदर्थद्वयमस्ति तयोः धात्वर्थे अन्वयः अस्ति इति कृत्वा कार्यकरणभावः उक्तः तृतीये नै नास्ति चेत् लिङ्गर्थः धात्वर्थे अन्वयति सर्वेपि लिङ्गर्थाः धात्वर्थे अनुयन्ति इति कृत्वा तृतीयः कार्यकरणभावः उक्तः इदानीं चतुर्थस्थले अभावस्य को अन्वयः भवति इत्येतदादाय निरूपणं क्रियते लिङ् असमभिव्याहृत नयर्थप्रकारक अत्र चतुर्थपञ्चमयोः अभावं प्रकारीकृत्य कियन्तः प्रकारविशेषभावाः भवन्ति तदादाय कार्यकारणभावः निरूप्यते लिङ् असमभिव्याहृत नै इत्यत्र यत्र लिङ् नापेक्षते नै अस्ति इति स्थलं स्वीकार्यं किं तत् स्थलम् इति चेत् रामः न पचति इति भवतु रामः न पचति तत्र लिङ् नास्ति नै पदमस्ति नैयायिकरीत्या कथमत्र शाब्दबोधः इति चेत् पाकस्य पचति इत्यत्र पाकः धात्वर्थः पाकरूपधात्वर्थस्य कृतौ अनुकूलतासम्बन्धेन अन्वयः अतः पाकानुकूला कृतिः इत्यर्थः भवति पाकानुकूला कृतिः तादृशकृतिः न पचति इति अस्ति वाक्यं कः अर्थः इति चेत् पाकं न करोति इति न करोति नाम तादृशकृतिः तस्य नास्ति चैत्रः न पचति इति स्वीक्रियते चेत् चैत्रस्य पाकानुकूलकृतिर्नास्ति इत्यर्थः तस्मात् कृतिः इति आख्यातार्थः कृतिः अभावे नयर्थे अभावे प्रतियोगितासम्बन्धेन अन्वेति तर्हि पाकानुकूला या कृतिः तादृशकृतिप्रतियोगिकः अभावः कृतेः अभावः तादृश अभाववान् चैत्रः तर्हि कथं बोधो भवति इति चेत् चैत्रः पाकानुकूलकृत्यभाववान् इति बोधो भवति तर्हि अत्र नयर्थस्य क्व अन्वयः जातः इति चेत् पदार्थे प्रथमान्त पदस्य यः अर्थः तत्र अन्वयः भवति इति
अतः अभावनिष्ठ लिङ् असमभिव्याहृतस्थले नयर्थः यः अभावः सः प्रथमान्तपदार्थे अन्वेति। तर्हि अभावनिष्ठ प्रकारतानिरूपित विशेष्यताश्रयः भवति प्रथमान्तपदार्थः इत्येवम्। तादृशप्रकारविशेष्यभावमादाय चतुर्थः कार्यकारणभावः उच्यते। लिङ् असमभिव्याहृत नयर्थ निष्ठप्रकारतानिरूपित विशेष्यता अनेन सम्बन्धेन शाब्दबोधः प्रथमान्तार्थे प्रथमान्तप्रातिपदिकार्थे आनीयते। नयर्थ निष्ठप्रकारतानिरूपितविशेष्यता प्रथमान्तार्थे अस्ति। तादृशी विशेषता शाब्दबोधनिरूपिता अस्ति इति कृत्वा शाब्दबोधः इति यत् कार्यं तत् प्रथमान्तार्थरूपविषये आनीयते। तस्मिन् प्रथमान्तार्थरूपविषये प्रथमान्तपदजन्य उपस्थितिरपि विशेष्यतासम्बन्धेन वर्तते, कारणमप्यस्ति। अतः प्रथमान्तचैत्रादिपदं तादृशप्रथमान्तप्रातिपदिकजन्याया उपस्थितिः चैत्रोपस्थितिः सा च उपस्थितिः विशेष्यतासम्बन्धेन चैत्रे प्रथमान्तपदार्थे अस्ति इति कृत्वा एकः कार्यकारणभावः। नयर्थ प्रथमान्तार्थयोः प्रकारविशेष्यभावमादाय चतुर्थः कार्यकारणभावः अत्र सम्पादितः अस्ति, उक्तः अस्ति। इदानीं पञ्चमः। पूर्वं किमुक्तं? लिङ् यत्र नास्ति तत्र नयर्थः अभावः प्रथमान्तार्थे अन्वेति। कृत्यभाववान् चैत्रः, चैत्रः पाकानुकूलकृत्यभाववान् इति बोधो भवति इति पूर्वं निरूपितम्। इदानीं यदि लिङ् अस्ति तर्हि नयर्थः को अन्वेति इति विचारः क्रियते। लिङ्गप्यस्ति नयप्यस्ति चेत् इदं स्थलं भविष्यति, नै समभिव्याहृतलिङ्गर्थे इति। न कलञ्जं भक्षेदित्येव अत्र स्थलं ग्राह्यं पञ्चमस्थले। लिङ्गपि अस्ति नयपि अस्ति। अत्र नयर्थः को अन्वेति इति चेत् धात्वर्थे अन्वेति इति। पूर्वं निरूपितं बलवदनिष्ठ अननुबन्धित्वं नयर्थे अन्वेति। नयर्थः धात्वर्थे अन्वेति, अभावः धात्वर्थे अन्वेति। यदि लिङ् अस्ति तर्हि अभावः धात्वर्थे अन्वेति। लिङ् नास्ति चेत् अभावः प्रथमान्तार्थे अन्वेति। लिङ् अस्ति चेत् अभावः धात्वर्थे अन्वेति। अतः अन्यः प्रकारविशेष्यभावः अत्र सम्पन्नः। लिङ् समभिव्याहृत नयर्थनिष्ठप्रकारता, नयर्थः अभावः, अभावनिष्ठप्रकारता निरूपितविशेष्यता धात्वर्थे वर्तते। स्पष्टमस्ति। यतोहि बलवदनिष्ठ अननुबन्धित्वम् अभावे अन्वितं। तादृश अभावः धात्वर्थे अन्वेति चेत् कलञ्जभक्षणस्य बलवदनिष्ठ अननुबन्धित्वाभावः वक्तुं शक्यते, नाम अनुबन्धित्वं वक्तुं शक्यते। अतः अभावस्य धात्वर्थे अन्वयः इष्यते। अभावनिष्ठप्रकारतानिरूपितविशेष्यता धात्वर्थे अस्ति इति स्थितिः। तर्हि तादृशविशेष्यतासम्बन्धेन अभावनिष्ठप्रकारतानिरूपितविशेष्यतासम्बन्धेन शाब्दबोधः धात्वर्थे आनीयते। तदेव अत्र उक्तं नयर्थप्रकारकशाब्दबोधे। तादृशनयर्थनिष्ठप्रकारतानिरूपितविशेष्यतासम्बन्धेन शाब्दबोधं प्रति, शाब्दबोधः अत्र इदानीं क्व आनीतः इति चेत् धात्वर्थे आनीतः। तादृशशाब्दबोधं प्रति धातुजन्योपस्थितिः कारणं। धात्वर्थरूपविषये शाब्दबोधः आनीतः। तस्मिन्नेव धात्वर्थे विषये धातुपदजन्य उपस्थितिः, धातुः भक्षण, नाम अत्र भक्षणसम्बन्धी धातुः भक्षे इति धातुरस्ति, तज्जन्य उपस्थितिः पदार्थोपस्थितिः विशेष्यतासम्बन्धेन भक्षणरूपधात्वर्थे वर्तते इति कृत्वा पञ्चमः कार्यकारणभावः सम्पन्नः भवति इत्येवम्। एवञ्च चतुर्थपञ्चमकार्यकारणभावौ ये वर्तेते, यौ वर्तेते तयोः नयर्थस्य प्रकारत्वमादाय निरूपणमस्ति। यदि लिङ् नास्ति चेत् नयर्थः प्रथमान्तार्थे अन्वेति। लिङ् अस्ति चेत् नयर्थः धात्वर्थे अन्वेति इति नयर्थं प्रकारीकृत्य यावन्तः प्रकारविशेष्यभावाः सम्पद्यन्ते तदादाय चतुर्थपञ्चमकार्यकरणभावौ निरूपितौ। इदानीं षष्ठः कार्यकारणभावः उच्यते।
षष्ठसप्तमयोः कार्यकारणभावयोः आख्यातार्थकृतेः क्व क्व अन्वयः भवति इत्यंशमादाय निरूपणमस्ति। तत्र आख्यातार्थकृतिः यदि नै नास्ति तर्हि तत्र प्रथमान्तार्थे अन्वेति, यदि नै अस्ति तर्हि तत्र नयर्थे अभावे अन्वेति इत्येवं कृतिः अन्यत्र अन्यत्र अन्वेति स्थलविशेषे। अतः कृतिं प्रकारीकृत्य प्रकारविशेष्यभावाः भिद्यन्ते, तदनुसारेण कार्यकारणभावोऽपि भिद्यते, तदत्र निरूप्यते। नै असमभिव्याहृत आख्यातार्थकृतिप्रकारकबोधे प्रथमान्तपदजन्योपस्थितिः कारणं। नै शब्दः नापेक्षते, नञ् नापेक्षते। स्थलमस्ति चैत्रः पचति इति स्थलं भवतु। चैत्रः पचति। कथं नैयायिकमते शाब्दबोधः इति चेत् चैत्रः पाकानुकूलकृतिमान्, धात्वर्थः पाकः कृतौ अन्वेति, कृतिः चैत्रे अन्वेति, पाकः कृतौ अन्वेति, कृतिः आख्यातार्थकृतिः चैत्रे अन्वेति। तस्मात् कृतिनिष्ठप्रकारतानिरूपितविशेष्यताश्रयः भवति चैत्रः। अयमेकः प्रकारविशेष्यभावः। एनं प्रकारविशेष्यभावमादाय अयं कार्यकरणभावः अस्ति। कृतिनिष्ठप्रकारतानिरूपितविशेष्यतासम्बन्धेन शाब्दबोधः तत्र प्रथमान्तार्थे आनेतुं शक्यते। यतोहि कृतिः प्रथमान्तार्थे प्रकारीभूता अस्ति। अतः नै असमभिव्याहृत आख्यातार्थकृतिनिष्ठप्रकारतानिरूपितविशेष्यतासम्बन्धेन शाब्दबोधं प्रति, शाब्दबोधः अनेन सम्बन्धेन प्रथमान्तार्थे आनीतः अस्ति। तादृशशाब्दबोधं प्रति प्रथमान्तपदजन्योपस्थितिः कारणं। प्रथमान्तपदं चैत्रपदं प्रातिपदिकं, तज्जन्य उपस्थितिः अपि विशेष्यतासम्बन्धेन चैत्रपदार्थे वर्तते इति कृत्वा एकः षष्ठः कार्यकारणभावः अत्र सम्पन्नः अस्ति, उक्तः भवति। एवं चैत्रः पचति इति वाक्यमादाय कृतिः प्रथमान्तार्थे अन्वेतीत्य प्रकारविशेष्यभावमादाय च षष्ठः कार्यकारणभावः निरूपितः। सप्तमः नै समभिव्याहृत आख्यातार्थकृतिप्रकारकशाब्दबोधे नैपदजन्योपस्थितिः कारणम् इत्येवम्। अत्रापि कृतिप्रकारक कृतिं प्रकारीकृत्य प्रकारविशेषभावः एव चिन्त्यते, परन्तु स्थलं कथमपेक्षते? नै समभिव्याहारः अपेक्षते इत्येवम्। अत्र यद्यपि नै समभिव्याहृतमित्येव लिखितं, तथापि नै समभिव्याहारः अपेक्षते, लिङ् समभिव्याहारः नापेक्षते इति स्थितिः अत्र वक्तव्या। कथं स्थितिर्वक्तव्या इति चेत् नै समभिव्याहारः अपेक्षते, लिङ् समभिव्याहारः नापेक्षते इति। एतत् किमर्थमिति अहं कालान्तरे वदामि। तर्हि नै समभिव्याहृत लिङ् असमभिव्याहृत आख्यातम् इति किञ्चित् ग्राह्यं। किं तद्भवति इति चेत् न पचति, चैत्रः न पचति इत्येव। अत्र नञ् पदमस्ति, लिङ् नास्ति इत्येवं। चैत्रः न पचति। कथं बोधः इति चेत् पाकानुकूलकृत्यभाववान् चैत्रः इत्येवं बोधः। अयम् अंशः पूर्वम् अयं निरूपितः अस्ति, इदं वाक्यं पूर्वं निरूपितं मया। पाकः कृतौ अन्वेति, धात्वर्थः आख्यातार्थकृतौ अन्वेति, पाकानुकूला कृतिरिति भवति। कृतिः अभावे अन्वेति, अप्रतियोगितासम्बन्धेन तादृशपाकानुकूलकृत्यभावः इति। अभावः नयर्थः अभावः प्रथमान्तार्थे अन्वेति, चैत्रः पाकानुकूलकृत्यभाववान् इत्येवं बोधो भवति इति स्थितिः। अतः नै समभिव्याहृत लिङ् असमभिव्याहृत आख्यातार्थः या कृतिर्वर्तते, तादृशकृतिः अत्र अभावे अन्वेति। तस्मात् कृतिनिष्ठप्रकारतानिरूपितविशेष्यताश्रयः भवति अभावः। यतोहि कृत्यभाववान् चैत्रः इति वक्तव्यं, कृत्यनन्तरम् अभावः अस्ति इति कृत्वा कृतिः अभावे अन्वेति। अतः एकः प्रकारविशेष्यभावः सम्पन्नः।
एतादृशविजातीयकृति विजातीय नाम नञ् समभिव्याहृत लिङ् असमभिव्याहृत आख्यातार्थ कृतिनिष्ठप्रकारता निरूपितविशेषता आश्रयः भवति अभावः। अनेन सम्बन्धेन तादृशविशेष्यतासम्बन्धेन शाब्दबोधः अभावरूपविषये आनीयते। कृतिनिष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबोधं प्रति नञ्पदजन्योपस्थितिः कारणम्। अभावे शाब्दबोधः आनीतः अभावरूपविषये, तस्मिन् अभावे विषये नञ्पदजन्य उपस्थितिः, नञ्पदजन्योपस्थितिः अभावोपस्थितिः, तादृश उपस्थितिः ज्ञानं विशेष्यतासम्बन्धेन अभावे वर्तते इति कृत्वा अयमेकः कार्यकारणभावः सम्पन्नः इत्येवम्। अत्र मया उक्तं नञ् समभिव्याहृत लिङ् असमभिव्याहृत आख्यातार्थः इति वक्तव्यं। यद्यपि ग्रन्थेनोक्तं तथापि तत् निरूपणीयमिति। किमर्थम् इति चेत् नञ् समभिव्याहृत आख्यातार्थकृतिः कृतिनिष्ठप्रकारता निरूपितविशेषतासम्बन्धेन शाब्दबोधत्वावच्छिन्नं प्रति नञ्पदजन्योपस्थितिः कारणम् इति यदि कार्यकरणभावः उच्यते तर्हि तत्र व्यभिचारः भवति। कथम्? नञ् समभिव्याहृत आख्यातार्थकृतिः लिङ् असमभिव्याहृतमिति यदि अत्र न दीयते चेत् नञ् समभिव्याहृत लिङ् समभिव्याहृतकृतिः इति यदि स्वीक्रियते, यथा न कलञ्जं भक्षयेत् इत्यस्ति, तत्र न कलञ्जं भक्षयेत् इत्यस्मिन् स्थले कृतिः क्व अन्वेति इति चेत् प्रथमान्तं किञ्चित् पदमध्याहृत्य कृतिः तत्र अन्वेति इति वक्तव्यं। यतोहि प्रथमान्तं पदं किञ्चित् नास्ति चेत् नैयायिकानां तथा कर्तरिप्रयोगे सामान्यतः कर्तरिप्रयोगे कर्मणि प्रयोगे शाब्दबोधः न भवति इति प्रथमान्तं पदं किञ्चित् अध्याहर्तव्यमेव भवति, प्रथमान्तार्थमुख्यविशेषकत्वनियमरक्षणार्थम्। अतः न कलञ्जं भक्षयेत् इत्यत्र तत्र मनुष्यसामान्येन इत्येवं तादृशपुरुषः न कलञ्जं भक्षयेत् इत्येवं पुरुषादिपदं तत्र अध्याहर्तव्यं भवति। तर्हि अध्याहारः क्रियते चेत् तादृश अध्याहृतप्रथमान्तार्थे कृतेः अन्वयः अस्ति इति भवति। इदानीं किं स्थलं स्वीकृतमिति चेत् नञपि अस्ति लिङपि वर्तते न भक्षयेदिति। तर्हि तत्र कृतेः अभावे अन्वयः नास्ति, लिङ् अस्ति इति कृत्वा। लिङ् अस्ति चेत् अभावः धात्वर्थे अन्वेति, तस्मात् कृत प्रथमान्तार्थे अभावो नान्वेति, अभावे बलवदनिष्ठ अननुबन्धित्वम् अन्वेति। लिङ् नै इत्येतद्द्वयमप्यस्ति चेत् अभावे बलवदनिष्ठ अननुबन्धित्वस्य अन्वयः अस्ति इति पूर्वमस्माभिः दृष्टमस्ति। तर्हि अत्र कृतेः प्रथमान्तार्थे एव अन्वयः अस्ति, कृतेः प्रथमान्तार्थे एव अन्वयः। यदि लिखितकार्यकारणभावः स्वीक्रियते चेत् नञ् समभिव्याहृत आख्यातार्थकृतिः इत्यनेन न कलञ्जं भक्षयेदित्यत्र कृतिरपि इत्यत्र विद्यमाना कृतिरपि स्वीकर्तुं शक्यते। यतोहि सापि कृतिः आख्यातार्थकृतिः, तत्रापि यद् आख्यातमस्ति तद् नञ् समभिव्याहृतमेव अस्ति, न भक्षयेदिति। नञ् समभिव्याहृत आख्यातं नाम न भक्षयेत्, न कलञ्जं भक्षयेदित्यत्र विद्यमानं भक्षयेदित्यत्र आख्यातं, तदर्थः कृतिः तादृशकृतिनिष्ठप्रकारतानिरूपितविशेष्यतासम्बन्धेन शाब्दबोधः प्रथमान्तपदार्थे अस्ति। परन्तु तस्मिन् प्रथमान्तपदार्थे नञ्पदजन्योपस्थितिः विशेष्यतासम्बन्धेन नास्ति इत्येवं व्यभिचारः स्यात्। कार्यं यस्मिन् विषये वर्तते, शाब्दबोधः यस्मिन् विषये प्रथमान्तार्थे अध्याहृतपुरुषः इत्येवं पुरुषपदम् अध्याहृतं, तादृशपुरुषे शाब्दबोधः विषयतासम्बन्धेन अस्ति। नञ् समभिव्याहृत आख्यातार्थकृतिनिष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबोधः पुरुषपदार्थे अस्ति। तत्र नैपदजन्य उपस्थितिः इति यत् कारणं तन्नास्ति इति कृत्वा व्यभिचारः स्यात्, व्यतिरेकव्यभिचारः स्यात्। कारणं नास्ति, कार्यमस्ति इति। अतस्तद्वारणार्थं नञ् समभिव्याहृत लिङ् असमभिव्याहृतं यदाख्यातं तदर्थकृतिप्रकारकमित्येवं वक्तव्यं। वारणं कथम् इति चेत्
प्रकृतस्थले कृतिनिष्ठप्रकारतानिरूपितविशेष्यतासम्बन्धेन शाब्दबोधः पुरुषे आनीतः। इदानीं तथा वक्तुं न शक्यते। किमर्थम्? आख्याते लिङ् असमभिव्याहृतत्वमपि दत्तम्। न भक्षयेदित्यत्र लिङ् समभिव्याहारः एव अस्ति, लिङ् असमभिव्याहारो नास्ति इति कृत्वा, वस्तुतः लिङ् समभिव्याहारो नाम लिङ् आख्यातम् एकमेव अस्ति, आख्यातापेक्षया लिङ् इति पृथक् पदं नास्ति, अथवा लिङ् इत्यपेक्षया आख्यातं पृथक् पदं नास्ति। तत्र लिङ् असमभिव्याहृतं नाम लिङ् अघटितं वाक्यमित्यर्थः। लिङ् अघटितवाक्यस्थं यदाख्यातम् इत्येवम्। तादृश आख्यातमेव अत्र ग्राह्यं। तेन नकलञ्जं भक्षयेदित्यत्र विद्यमानं यदाख्यातं तत् स्वीकर्तुं न शक्यते। यतोहि तद्वाक्यं लिङ् घटितमेव अस्ति, लिङ् अघटितं नास्ति। अतः अनायत्य किं ग्राह्यं भवति? न पचति चैत्रः, चैत्रो न पचति इत्येव ग्राह्यं भवति। यतोहि तत्र नै समभिव्याहारोऽप्यस्ति, लिङ् अघटितत्वमपि वाक्यस्य अस्ति। अतः लिङ् नै असमभिव्याहृत, लिङ् असमभिव्याहृत आख्यातं न पचति इति इत्र विद्यमानम् आख्यातं। तदर्थकृतिः प्रथमान् नै अत्र अभावे एव अन्वेति, न पचति इत्यस्मिन् स्थले अभावे एव अन्वेति इति कृत्वा कृतिनिष्ठप्रकारतानिरूपितविशेष्यता सम्बन्धेन शाब्दबोधः अभावे अस्ति। तत्र नैपदजन्योपस्थितिः अपि विशेष्यतासम्बन्धे नास्ति इति कृत्वा व्यतिरेकव्यभिचारः नास्ति, अन्वयसहचारः एव वर्तते इत्येवं निरूपणं कर्तुं शक्यते। कदा इति चेत् आख्याते लिङ् अघटितत्वम् अथवा लिङ् असमभिव्याहृतत्वम् अथवा लिङ् अघटितवाक्यस्थत्वम् इति आख्याते यदि विशेषणं दीयते चेत् व्यतिरेकव्यभिचारः वारयितुं शक्यते इत्येवम्। अस्तु, आहत्य आदिमेषु त्रिषु कार्यकारणभावेषु लिङ्गर्थं प्रकारीकृत्य यावन्तः प्रकारविशेषभावाः सम्भाव्यन्ते, नै अस्ति चेत् नै नास्ति चेदित्येवं रीत्या त्रयः प्रकारविशेषभावाः सम्भाव्यन्ते इति कृत्वा त्रयः कार्यकारणभावाः निरूपिताः। चतुर्थपञ्चमयोः अभावं प्रकारीकृत्य यावन्तः प्रकारविशेषभावाः भवन्ति तदादाय कार्यकारणभावाः निरूपिताः। नाम कार्यकारणभावो निरूपितो, यतोहि द्वौ प्रकारविशेषभावो भवतः इति कृत्वा। षष्ठसप्तमयोः कृतिं प्रकारीकृत्य यावन्तः प्रकारविशेषभावाः भवन्ति, नाम प्रकारविशेषभावद्वयं भवति। तदनुसारेण कार्यकारणभावद्वयम् अत्र प्रतिपादितम्। आहत्य लिङ्गर्थं नयर्थं कृतिञ्च प्रकारीकृत्य सप्त प्रकारविशेषभावाः भवन्ति इति कृत्वा सप्तकार्यकारणभावाः नैयायिकानां मते भवेयुः, कार्यकारणभावाः भवेयुः इत्येवं। भवतां मते सप्तकार्यकारणभावाः स्युः, मन्मते तथा नास्ति इत्येवं। भवन्मते अधिकं गौरवमस्ति इत्येवम् आपादनम्। इदं सर्वं लिङ्गर्थस्य तादृग्रूपत्वे अङ्गीक्रियमाणे भवति इत्येवम् आपादनमस्ति। अस्य व्याख्यानं किञ्चित् इत्यादि अग्रे भविष्यति, तद् अग्रिमकक्षायां पश्यामः। नमस्कारः।